हिरण्यवर्णामिति पञ्चदशरथस्य सूक्तस्य आनन्दकरदमचिक्लेन्द्रिराशुता ऋषयः श्रीरग्निश्च देवता सूक्तेऽस्मिन्नाद्यास्ति सुरोऽनुष्टुभः कांसोऽस्मिति चतुर्थी बृहति चन्द्रां प्रभासाम् आदित्यवर्णेति पञ्चमी षष्ठ्यौ त्रिष्टुभौ ततोऽष्टावनुष्टुभः ताम् महावः इति पञ्चदशि प्रस्तारपङ्क्तिश्छन्दस्का इति नानाछन्दांसि हिरण्यवर्णामिति बीजां कांसोऽस्मितामिति शक्तिः ताम् महावः जातवेद इति कीलकाम् श्रीमहालक्ष्मी प्रीत्यार्थे पाठे विनियोगः ध्यानम् अरुणकमलसंस्था तद्रजा कुञ्जवर्णाम् करकमलधृतिष्ठा भीतियुग्माम्बुधा च मणिमकुटविचित्रालङ्कृता कल्पजाले सकलभुवनमाता सन्ततं श्रीश्रियै नमः। हरिः ओम्। हिरण्यवर्णां हरणे सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गावस्वं पुरुषानः अश्वपूर्वामृतमध्यां हस्तिनादा प्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मादेवी दुसताम् कांसोऽस्मितां हिरण्यं प्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपाह्वये श्रियाम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनश्च तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो यायान्तराह्याश्च बाह्या अलक्ष्मीः उपेतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमिद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्णुदमे गृहात् गन्धद्वारां दुराधरसां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपाह्वये श्रियाम् मनसः काममाकूतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपः सृजन्तु स्निग्धानि चिक्लेतवशमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां योत्कर्णीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यश्वान विन्देयं पुरुषानः या शुचि प्रयतो भूत्वा जुहुयादाज्यमन्वः शोक्तां पञ्चदशरसं च श्रीकामः सततं जपे
पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममयि सन्निधत्स्व पद्मानने पद्मऊरू पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीवर्चस्वमायुष्य